विष्णवे प्रभ विष्णवे ओम नमो विष्णवे प्रभ विष्णवे श्री वैष्णवाय उवाच श्रुत्वा धर्मान शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषिता युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेकं परायणं स्तुवन्तं कं कमर्चन्तं प्राप्नुर्मानवाशुभम् को धर्मः सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णानसहस्रेण पुरुषं सदतोदितः तमेव चार्चय नित्यं भुक्ता पुरुषमव्ययम् ध्यानं सुवर्णमस्यैश्च यजमानस्य मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवर्णित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षैः सवैरच्चै नरस्तदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्याप्यता।